दयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवर्धिरवाप्यते ये तु कर्माणि दैनन्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषां समुद्धर्ता मृत्युसंसारमगरा भवानि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अधचित्तं महादातुं न शक्नोषि मयि स्थिरम् अभ्यासेन ततः मामिच्छातुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मज्जोगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखाक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनिपेक्षः शुचिर्दक्षः उदासीनो गतव्यदः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् मे प्रियः वनशत्रौ च मित्रे च मानापमानयोः ज्ञातोष्णसुखदुःखेषु लिङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् स्तनिके च स्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु सर्वाणि मुखं यथोक्तं पर्युपासते सर्वकामपरमाः भक्तास्ते तीव्रमे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः।